प्रिय दोस्तों नमस्कार। आज हम आपको इस वीडियो में भगवत गीता के चौथे अध्याय को सुनाने का प्रयास कर रहे हैं। तो चलिए हम भगवत गीता के चौथे अध्याय, जिसका नाम है ज्ञान कर्म संन्यास योग, इसे आप ध्यान से भगवान श्री कृष्ण को याद करते हुए सुने। तो चलिए हम इसे शुरू करते हैं। श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तं वाहनमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तिम् इमं राजर्षयो विदुः सः कालेनेह महता योगो नष्टः परन्तपः स एवं यमया तेद्य योगो नष्टः पुरन्तप भक्तोऽसि मे सखा चेति रहस्यं ह्योतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनीतिं मे व्यतीतानि जानानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्यवयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्य एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्माया मापुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वात्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्गच्छन्तः कर्मणां सिद्धिं यजन्तः इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां वृद्धकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं। किं कर्म किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यापि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सः युक्तः कृत्सकर्मकृत्। यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृक्षालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्मः समग्रं प्रविलीयते। ब्रह्मापर्णं ब्रह्म हवे ब्रह्मग्रो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना।
दैवमेवापरे योग्यं योगिनः पर्युपासते। ब्रह्माज्ञावर्परे यज्ञं यज्ञेनैवोपजुह्यति। श्रोतादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्यति। शब्दादीन्विषयानन्य इन्द्रियाग्निषु जुह्यति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगान्नो जुह्यति ज्ञानदीपिते। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रतः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणः। अपरे नियताहारः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः। यज्ञसृष्टामृतभुजो यान्ति ब्रह्म सनातनं। नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुतु सत्तमः। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे। कर्मजान्विद्धि तान् सर्वान् नैवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानज्ञः परन्तप। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्राणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहमेवं याज्ञसि पाण्डव। येन भूतान्यशेषेण तक्षस्यान्मन्यथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः। सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि। यथैधांसि समृद्धोऽग्निः भस्मैसात् कुरुतेऽर्जुनः। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं पवित्रमहि विद्यते। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते। श्रद्धां वल्लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्ति चिरेणाधिगच्छति। अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। योगं संन्यस्तकर्माणं ज्ञानसंतृष्य संशयम्। आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जयः। तस्मादज्ञानसम्भूतं हस्तं ज्ञानासीनात्मनः। स्थित्वैन संशयं योगां मा तिष्ठोत्तिष्ठ भारतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दिव्यज्ञानयोगो नाम चतुर्थोऽध्यायः। हरिः ओम्। इमं विवस्वते योगं प्रोक्तं वाहनमव्ययं। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तिम् इमं राजर्षयो विदुः। सः कालेनेह महता योगो नष्टः परन्तपः। स एवां यमया तेद्य योगो नष्टः पुरन्तप। भक्तोऽसि मे सखा चेति रहस्यं ह्योतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः। कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनीति मे व्यतीतानि जानामि तव चार्जुन। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्। प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत
अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्य एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतराग भय क्रोधा मन्मायामापुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वात्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्गच्छन्तः कर्मणां सिद्धिं यजन्तः इह देवता। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः। तस्य कर्तारमपि मां वृद्धकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा। इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं। किं कर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यापि बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सः युक्तः कृत्सकर्मकृत्। यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः। कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः। शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः। समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः। यज्ञायाचरतः कर्मः समग्रं प्रविलीयते। ब्रह्मापर्णं ब्रह्म हवे ब्रह्मग्रो ब्रह्मणाहुतं। ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे योग्यं योगिनः पर्युपासते। ब्रह्माज्ञावर्परे यज्ञं यज्ञेनैवोपजुह्यति। श्रोतादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्यति। शब्दादीन्विषयानन्य इन्द्रियाग्निषु जुह्यति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगान्नो जुह्यति ज्ञानदीपिते। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे। स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रतः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे। प्राणापानगतिरुद्ध्वा प्राणायामपरायणः। अपरे नियताहारः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः। यज्ञसृष्टामृतभुजो यान्ति ब्रह्म सनातनं। नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुतु सत्तम। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे। कर्मजान्विद्धि तान् सर्वान् नैवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानज्ञः परन्तप। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते।
तद्विद्धि प्राणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं याज्ञसि पाण्डव येन भूतान्यशेषेण तक्षस्यान्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि यथैधांसि समृद्धोऽग्नि भस्मैसात् कुरुतेऽर्जुनः ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमहि विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धां वल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्ति चिरेणाधिगच्छति अज्ञश्च श्रद्धिधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगं संन्यस्तकर्माणं ज्ञानसंतृष्य संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जयः तस्मादज्ञानसम्भूतं हस्तं ज्ञानासीनात्मनः सित्वेन संशयं योगां मातिष्ठोतिष्ठ भारतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दिव्यज्ञानयोगो नाम चतुर्थोऽध्यायः। हरिः ओम्। इमं विवस्वते योगं प्रोक्तं वाहनमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तिम् इमं राजर्षयो विदुः सः कालेनेह महता योगो नष्टः परन्तपः स एवां यमया तेद्य योगो नष्टः पुरन्तप भक्तोऽसि मे सखा चेति रहस्यं ह्योतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनीति मे व्यतीतानि जानामि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्य एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्माया मापुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वात्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्गच्छन्तः कर्मणां सिद्धिं यजन्तः इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां वृद्धकर्तारमव्ययम् न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न सबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किं कर्मेति कवयोऽप्यत्र मोहिताः
तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यापि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सः युक्तः कृत्सकर्मकृत्। यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृक्षालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्मः समग्रं प्रविलीयते। ब्रह्मापर्णं ब्रह्म हवे ब्रह्मग्रो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे योग्यं योगिनः पर्युपासते ब्रह्माज्ञावर्परे यज्ञं यज्ञेनैवोपजुह्यति। श्रोतादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्यति शब्दादीन्विषयानन्य इन्द्रियाग्निषु जुह्यति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगान्नो जुह्यति ज्ञानदीपिते। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रतः। अपाने जुह्यति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणः। अपरे नियताहारः प्राणान् प्राणेषु जुह्यति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञसृष्टामृतभुजो यान्ति ब्रह्म सनातनं। नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुतु सत्तमः। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान्विद्धि तान् सर्वान् नैवं ज्ञात्वा विमोक्षसे। श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्राणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहमेवं याज्ञसि पाण्डव येन भूतान्यशेषेण तक्षस्यान्मन्यथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि। यथैधांसि समृद्धोऽग्निः भस्मैसात् कुरुतेऽर्जुनः ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं पवित्रमहि विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते। श्रद्धां वल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्ति चिरेणाधिगच्छति। अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। योगं संन्यस्तकर्माणं ज्ञानसंतृष्य संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जयः। तस्मादज्ञानसम्भूतं हस्तं ज्ञानासीनात्मनः स्थित्वेन संशयं योगां मा तिष्ठोत्तिष्ठ भारतः। ॐ तत्सदिति
श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दिव्यज्ञानयोगो नाम चतुर्थोऽध्यायः। हरिः ओम्। इमं विवस्वते योगं प्रोक्तं वाहनमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तिम् इमं राजर्षयो विदुः सः कालेनेह महता योगो नष्टः परन्तपः। स एवं यमया तेद्य योगो नष्टः पुरन्तप। भक्तोऽसि मे सखा चेति रहस्यं ह्योतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनीति मे व्यतीतानि जानामि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्य एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्माया मापुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वात्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्गच्छन्तः कर्मणां सिद्धिं यजन्तः इह देवता। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां वृद्धकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं। किं कर्म किं कर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यापि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सः युक्तः कृत्सकर्मकृत्। यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृक्षालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्मः समग्रं प्रविलीयते। ब्रह्मापर्णं ब्रह्म हवे ब्रह्मग्रो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे योग्यं योगिनः पर्युपासते
ब्रह्माज्ञावर्परे यज्ञं यज्ञेनैवोपजुह्यति श्रोतादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्यति शब्दादीन्विषयानन्य इन्द्रियाग्निषु जुह्यति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगान्नो जुह्यति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रतः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञसृष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुतु सत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान्विद्धितान् सर्वान् नैवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्राणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं याज्ञसि पाण्डव येन भूतान्यशेषेण तक्षस्यान्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि यथैधांसि समृद्धोऽग्नि भस्मैसात् कुरुतेऽर्जुनः ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमहि विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धां वल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्ति चिरेणाधिगच्छति अज्ञश्च श्रद्धिधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगं संन्यस्तकर्माणं ज्ञानसंतृष्य संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जयः तस्मादज्ञानसम्भूतं हस्तं ज्ञानासीनात्मनः सित्त्वेन संशयं योगां मातिष्ठोत्तिष्ठ भारतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दिव्यज्ञानयोगो नाम चतुर्थोऽध्यायः। हरिः ओम्। इमं विवस्वते योगं प्रोक्तं वाहनमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तिम् इमं राजर्षयो विदुः सः कालेनेह महता योगो नष्टः परन्तपः स एवां यमया तेद्य योगो नष्टः पुरन्तप भक्तोऽसि मे सखा चेति रहस्यं ह्योतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनीति मे व्यतीतानि जानामि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्यवयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्।
परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्य एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतराग भय क्रोधा मन्मायामापुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वात्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्गच्छन्तः कर्मणां सिद्धिं यजन्तः इह देवता। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां वृद्धकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं। किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यापि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सः युक्तः कृत्सकर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्मः समग्रं प्रविलीयते। ब्रह्मापर्णं ब्रह्म हवे ब्रह्मग्रो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे योग्यं योगिनः पर्युपासते ब्रह्माज्ञावर्परे यज्ञं यज्ञेनैवोपजुह्यति। श्रोतादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्यति शब्दादीन्विषयानन्य इन्द्रियाग्निषु जुह्यति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगान्नो जुह्यति ज्ञानदीपिते। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रतः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणः। अपरे नियताहारः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञसृष्टामृतभुजो यान्ति ब्रह्म सनातनं। नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुतु सत्तम। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान्विद्धि तान् सर्वान् नैवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्राणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं
ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं याज्ञसि पाण्डव येन भूतान्यशेषेण तक्षस्यान्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि यथैधांसि समृद्धोऽग्नि भस्मैसात् कुरुतेऽर्जुनः ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमहि विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धां वल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्ति चिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगं संन्यस्तकर्माणं ज्ञानसंतृष्य संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जयः तस्मादज्ञानसम्भूतं हस्तं ज्ञानासीनात्मनः सित्त्वेन संशयं योगां मा तिष्ठोत्तिष्ठ भारतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दिव्यज्ञानयोगो नाम चतुर्थोऽध्यायः। हरिः ओम्।